अकर्मकक्रियापदमेव, अतः बालकः देवालयम् अटति इति न भवति, बालकः देवालये अटति इति वदामः। तर्हि अहं वने अटामि, अकर्मकक्रियापदं, कर्मपदं न भवति। वदन्तु वाक्यानि, के कुत्र किं कुर्वन्ति अटन्? अश्वत्थामः हिमालये भ्रमति। अश्वत्थामः हिमालये भ्रमति। वृद्धः प्रातःकाले भ्रमति। वृद्धः प्रातःकाले भ्रमति। अस्तु, उत्तमम्। मृगाः भोजनार्थं वने भ्रमन्ति। सत्यं माता, उत्तमम्। जनाः उद्याने भ्रमन्ति। अस्तु, अग्रे लिट्लकारः परोक्षभूतकालः। रामः, लक्ष्मणः, सीता च वने। क्रियापदं किम्? प्रेमुः अथवा बभ्रमुः। समीचीनं, समीचीनं। पाण्डवाः वनवासे अटनं कृतवन्तः किल इतस्ततः। वदन्तु वाक्यानि लिट्लकारः। रामलक्ष्मणौ सीताम् अन्वेषणार्थं बभ्रमतुः। भ्रेमतुः अथवा बभ्रमतुः। भीमसेनः सौकन्तिकपुष्पार्थं बभ्राम। सत्यमतः। आञ्जनेयः सीताम् अन्वेषणार्थं बभ्राम। सीताम् इति न, सीतायाः अन्वेषणार्थं। सीतायाः अन्वेषणार्थं। सत्यं, बभ्राम। उत्तमम्। नारद ऋषिः गीतं गायन् बभ्राम। सत्यमतः, सर्वदा नारायण नारायण इति गीतं गायन् बभ्राम। सर्वत्र बभ्राम, भ्रमणं कृतवान्। सत्यमेव। भवतु अग्रे। लुट्लकारः भ्रमिता। बालकः श्वः उद्यानं गन्ता, तत्र भ्रमिता। भक्ताः देवालयेभ्यः भ्रमितारः। देवालयेषु मतः, सप्तमी भक्ति। देवालयेषु भक्ताः देवालयेषु भ्रमितारः, கோயில்களில் சுற்றுவார்கள், சுற்றித் திரிவார்கள், அலைவார்கள். सत्यम्। अहं श्वः काशीनगरं गन्ता अस्मि, तत्र भ्रमिता अस्मि। ஜி கோயில் கோயிலா சுத்துறாங்க அப்படின்னு சொல்றேன் இல்லைங்களா ஜி? கோயில் கோயிலா சுத்துறாங்களா? देवालये देवालयेषु इत्यपि वक्तुं, देवालये देवालयेषु इत्यपि वक्तुं शक्यते, अथवा देवालयेषु इति साक्षात् वक्तुं शक्यते। धन्यवादः। यात्रिकाः अनेकेषु स्थलेषु भ्रमितारः। आगामि मासे सः तस्य पुत्रस्य विद्यालयप्रवेशनार्थं भ्रमिता। அவன் புள்ளிய ஸ்கூல்ல சேர்க்கறதுக்காண்டி அலைவான். सत्यं मतः। अस्तु, लिट्लकारः सामान्यभविष्यत्कालः। अहमद्य देवालये भ्रमिष्यामि। पुत्रः वयोमार्तं रुदति, अहं तत् क्रीणार्थं भ्रमिष्यामि। अस्तु,
त्वम् अद्य अद्य रात्रौ सायङ्काले भोजनानन्तरम् उद्याने भ्रमिष्यामि। उत्तमम्। त्वम् अद्य सायङ्काले भ्रमिष्यसि वा? त्वम् अद्य सायङ्काले भ्रमिष्यसि वा? अस्तु। अस्तु, भ्रमिष्यामि। अद्य अहम् उद्याने भ्रमिष्यामि। अद्य अहं वाटिकायां भ्रमिष्यामि। लोट्लकारः भ्रमतु। बालिका आतपे मा भ्रमतु। बालिका आतपे मा भ्रमतु। शिशवः आतपे मा भ्रमन्तु। छात्राः ग्रीष्मकाले अग्निवेलायां मा भ्रमन्तु। तव आतपवेलायां मा भ्रमन्तु। अहं प्रतिदिनम् आरोग्यार्थं भ्रमामि। சுற்றித் திரிய வேண்டும், அலைய வேண்டும்। इत्युक्ते तद् आरोग्यार्थं भ्रमणं कुर्मः किल, वाकिङ्ग् सर्वं तद् भ्रमति इति एव भवति। रात्रौ इतस्ततः मा भ्रम। मध्यमं पुरुष। अस्तु, रात्रौ इतस्ततः मा भ्रम। लङ्लकारः अहं प्रगतवर्षे डेल्लीनगरम् अगच्छम्। डेल्लीनगरे सर्वत्र अभ्रमम्। गतसप्ताहे अहं दर्शनार्थं मेल्बर्न् नगरे अभ्रमम्। शिबिरचालनार्थं ग्रामे नगरे सर्वत्र अभ्रमम्। उत्तमं मातः, समीचीनं। संस्कृतसम्भाषणशिबिरार्थं शिबिरचालनार्थम् इति मातुः समीचीनं। किं भवन्तः कुत्रापि न भ्रमणं कृतवन्तः वा? कृतवन्तः एव किल। गुरुजी இது சரியா இருக்கா பாருங்க। गतमासे वयं पर्यटनं कृत्वा विविधेषु नगरेषु अभ्रमाम। पर्यटनं टूर போயிட்டு நிறைய நகரங்களை சுற்றி பார்த்தோம்। प्रवासार्थं गत्वा वा? पर्यटनम् इत्यपि शब्दः भवति, प्रवासः इति शब्दः अपि भवति। प्रवासार्थं गत्वा सर्वत्र अभ्रमाम। सत्यं मातः, उत्तमं। विधिलिङ्गकारः भ्रमेत्। वदतु मातः। நேத்திக்கு மார்க்கெட் அப்படின்னா அந்த மால்னா விபணிம் தானப்பா? விபண்யாம் விபண்யாம் அகம் श्वः विपण्यां न श्वः नास्ति, ह्यः। सारी ह्यः विपण्याम् अभ्रमम्। अहं ह्यः वस्तुक्रयणार्थं विपण्याम् अभ्रमम्। सत्यमातः। विधिनिलकारः वृद्धः भ्रमेत्। वयं स्वास्थ्यार्थं भ्रमेम। वयम् आरोग्यार्थं भ्रमेम। सत्यमातः, उत्तमम्। सम्यक्, अस्तु, भवतु। अग्रे अस्ति आशीर्लिङ्लकारः। इच्छा अस्ति, भविष्यति इति आशा। तर्हि मम पादवेदना भविष्यति, तदा किं वदामि अहं भ्रम्यासम्। इच्छा अस्ति, परन्तु भ्रमणं कर्तुं झटिति कार्यं नास्ति तद्।
इति चेत् तत्र समयः न लभ्यते मम कृते। इच्छा अस्ति परन्तु एवं वदामि, अहं भ्रम्यासम्, अहं वृन्दावने भ्रम्यासम्। इच्छा अस्ति परन्तु एकस्मिन् दिने भविष्यति वा न, कदापि भविष्यति इति आशा। अहं विदेशे भ्रम्यासम्। भारतदेशे कोऽपि भोजनार्थं मा भ्रम्यात्। मा भ्रम्यात्। अस्तु, யாரும் சாப்பாடுக்காண்டி அலையக்கூடாது. अलेयकूडात् इति वा, मा भ्रमन्तु इति वा। ஆ. अस्तु, भवत्याः इच्छा अस्ति ते सर्वे एवं मा कुर्वन्तु इति। अस्तु, उत्तमम्। अतः किम् इच्छा नास्ति वा कुत्रापि भ्रमणं कर्तुं? இந்த நல்ல விஷயம் தெரிஞ்சுக்கிறதுக்காக அலையணுங்கிறது சொல்லலாமா குருஜி? अस्तु, वदतु मातः। ஞானாर्थं वयं ஞாनार्थं अनेकानि विषयानि ज्ञानार्थं भ्रम्यास्म। अनेकानां विषयाणां ज्ञानार्थं भ्रम्यास्म। विषयाणां भ्रम्यास्म। सत्यं मातः। इच्छा अस्ति परन्तु तद् एकं दिनं कार्यं नास्ति। भवतु। अहं कृष्णजन्मस्थाने भ्रम्यात्। सत्यं मातः, भ्रम्यासम्। इच्छा अस्ति मातुः तस्मिन् स्थाने सर्वत्र भ्रमणं करणीयमिति। अग्रे अस्ति लुङ्लकारः। अद्य प्रातः अभ्रमिषम्। अद्य आपणेषु अभ्रमिषम्। अद्य इति यद् भवति तद् लुङ्लकारः भवति। यदि भवान् प्रातःकाले सदा अभ्रमिष्यत् तर्हि भवतः स्वास्थ्यं सम्यक् अभविष्यत्। सत्यम्, उत्तमं मातः। यदि त्वम् आतपे मार्गे अभ्रमिष्यः तर्हि तव शिरोवेदना अवश्य अभविष्यत्। तव शिरोवेदना अभविष्यत्। सत्यं। குருஜி இன்னொன்னு எழுதியிருக்கேன். यदि वयम् आपणवीथ्याम् अभ्रमिष्याम तर्हि एव उत्तमानि वस्तूनि अप्राप्स्याम। आप्नोति इति क्रियापदं। सत्यम् अतः। सत्यमेव, आप्स्याम, प्राप्स्याम। यदि वयं सर्वत्र अटनं कृत्वा उत्तमानि वस्तूनि अस्माभिः प्राप्तव्यमिति आशा अस्ति, तर्हि यदि वयं विपणीषु अथवा आपणेषु प्रत्येकम् आपणं गत्वा अन्वेषणम् अकरिष्याम, तर्हि तत्र अभ्रमिष्याम, तर्हि उत्तमानि वस्तूनि प्राप्स्याम। द्वित्राः एव वदामः। संशयः अस्ति वा? कष्टमस्ति वा? गुरुजी இப்போ வேகமா சுத்தினா தலை சுத்தல். यदि त्वं வேகேன அப்ரமிஷ்யகனா தலை சுத்திக்கு என்ன சொல்றது குருஜி? शिरोभ्रमणं अभविष्यत्। शिरोत्तमनं। शिरोभ्रमणं तलसुत्तल। शिरोभ्रमणं தலையும் சுத்துறது. ஓகே ஓகே, शिरोभ्रमणं। यदि त्वम् अपतिष्यः। सत्यमतः।
अस्तु मित्राणि, भवतु कृपया प्रतिदिनं तत्र किमस्ति पूर्वमेव वयं वदामः कः धातुः इति निश्चयं कुर्मः, तदनन्तरमेव अभ्यासं कुर्वन्तः स्मः। इत्यतः भवन्तः गृहे उपविश्य एकवारं क्रियापदस्य रूपम् अभ्यासं कृत्वा तदनन्तरं वाक्यानाम् अभ्यासं कृत्वा आगत्य वाक्यानि वदामः। सर्वेभ्यः अपि लाभकराय भवति। भ्रमति धातोः अनन्तरं मिलति इति धातुः, मिल् धातुः पठितवन्तः वा? टु मीट् इति अर्थे भवति।